यजामहे सगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् भस्मधर कल्पयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां करेषिणे ईश्वरेकं सर्वभूतानां तामिहोपक्वये श्रियं दिव्यपरिमळगन्धां धारयामि अक्षतान् धवलान् दिव्यान् तिलतण्डुलमिश्रितान् अर्पयामि महाभक्त्या प्रसीद परमेश्वर। अलङ्करणार्थम् अक्षतान् समर्पयामि त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् वनस्पतिरसोपेतो गन्धाढ्योदोपवत्तमाः अग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाग्रापयामि दीपं दर्शयामि नैवेद्यं षड्रसोपेतं नानाभक्ष्यसमन्वितं दधिक्षीरकृतोपेतं नैवेद्यं प्रतिगृह्यताम्।